श्री पुरुषोत्तम सहस्रनाम श्री कृष्णाय नमः। पुराण पुरुषो विष्णु पुरुषोत्तम उच्यते। नाम्ना सहस्रं वक्ष्यामि तस्य भागवतोद्धृतम्। यस्य प्रसादाद्वागीशा प्रजेशा विभवोन्नता। क्षुद्रापि भवन्त्याशु श्रीकृष्णं तन्नतोऽस्म्यहम्। अनन्ता एव कृष्णस्य लीलानाम प्रवर्तिका। उक्ता भागवते गूढा प्रकटापि कुत्रचित्। अतस्तानि प्रवक्ष्यामि नामानि मुरवैरिणः। सहस्रं यैस्तु पठितं स्याच्छुकामृतम्। कृष्णनाम सहस्रस्य ऋषिरग्निर्निरूपितः। गायत्री च तथा छन्दो देवता पुरुषोत्तमः। विनियोगः समस्तेषु पुरुषार्थेषु वै मतः। बीजं भक्तप्रियः शक्तिः सत्यवागुच्यते हरिः। भक्तोद्धरणयत्नस्तु मन्त्रोऽत्र परमो मतः। अवतारित भक्तांशः कीलकं परिकीर्तितम्। अस्त्रं सर्वसमर्थश्च गोविन्दः कवचं मतम्। पुरुषो ध्यानमत्रोक्तः सिद्धि शरणसंस्मृतिः। तत्रादौ प्रथम स्कन्धनामानि। प्रथम स्कन्ध अधिकारलीला। श्रीकृष्णः सच्चिदानन्दो नित्यलीला विनोदकृत्। सर्वागमविनोदी च लक्ष्मीशः पुरुषोत्तमः। आदिकालः सर्वकालः कालात्मा माययावृतः। भक्तोद्धारप्रयत्नात्मा जगत्कर्ता जगन्मयः। नामलीलापरो विष्णुर्व्यासात्मा शुकमोक्षदः। व्यापी वैकुण्ठदाता च श्रीमद्भागवतागमः। शुकवागमृताब्धीन्दो शानकद्यखिलेष्टदः। भक्तिप्रवर्तकस्त्राता व्यासचिन्ता विनाशकः। सर्वसिद्धान्तवागात्मा नारदाद्यखिलेष्टदः। अन्तरात्मा ध्यान
तस्मै प्रणेता च भक्तवाक्परिपालकः ब्रह्मण्यदेवो धर्मात्मा भक्तानां च परीक्षकः आसन्नहितकर्ता च मायहितकरः प्रभुः उत्तराप्राणदाता च ब्रह्मास्त्रविनिवारकः सर्वतः पाणवपतिः परीक्षिच्छुद्धिकारणम् गूढात्मा सर्ववेदेषु भक्तैकहृदयङ्गमः कुन्तीस्तुत्यः प्रसन्नात्मा परमाद्भुतकार्यकृत् भीष्ममुक्तिप्रदः स्वामी भक्तमोहनिवारकः सर्वावस्थासु संसेव्य समः सुखहितप्रदः कृतकृत्यः सर्वसाक्षी भक्तस्त्रीरतिवर्धनः सर्वसौभाग्यनिलयः परमाश्चर्यरूपधृक् अनन्यपुरुषस्वामी द्वारकाभाग्यभाजनम् बीजसंस्कारकर्ता च परीक्षिज्ञानपोषकः सर्वत्र पूर्णगुणकः सर्वभूषणभूषितः सर्वलक्षणदाता च धृतराष्ट्रविमुक्तिदः सन्मार्गरक्षको नित्यं विदुरप्रीतिपूरकः लीलाव्यामोहकर्ता च कालधर्मप्रवर्तकः पाण्डवानां मोक्षदाता परीक्षित् भाग्यवर्धनः कलिनिग्रहकर्ता च धर्मादीनां च पोषकः सत्सङ्गज्ञानहेतुश्च श्रीभागवतकारणम् प्राकृतादृष्टमार्गश्च इति प्रथम स्कन्धनामानि द्वितीयस्कन्ध ज्ञानसाधनलीला श्रोतव्यः सकलागमैः कीर्तितव्यः शुद्धभावैः स्मर्तव्यश्चात्मवित्तमैः अनेकमार्गकर्ता च नानाविधगतिप्रदः पुरुषः सकलाधारः सत्त्वैकनिलयात्मभूः सर्वधेयो योगगम्यो भक्त्याग्राह्यसुरप्रियः जन्मादिशार्थककृतिर्लीलाकर्ता पतिः सताम् आदिकर्ता तत्त्वकर्ता सर्वकर्ता विशारदः नानावतारकर्ता च ब्रह्माविर्भावकारणं दशलीलाविनोदी च नानासृष्टिप्रवर्तकः
अनेककल्पकर्ता च सर्वदोषविवर्जितः। इति द्वितीयं स्कन्धनामन्ये। तृतीयस्कन्ध सर्गलीला। वैराग्यहेतुस्तीर्थात्मा सर्वतीर्थफलप्रदः तीर्थशुद्धैकनिलयः स्वमार्गपरिपोषकः। तीर्थकीर्तिर्भक्तगम्यो भक्तानुशयकार्यकृत् भक्ततुल्यः सर्वतुल्यः स्वेच्छा सर्वप्रवर्तकः। गुणातीतो नवद्यात्मा सर्गलीला प्रवर्तकः साक्षात् सर्वजगत्कर्ता महदादिप्रवर्तकः। माया प्रवर्तकः साक्षी मायारतिविवर्धनः आकाशात्मा चतुर्मूर्तिश्चतुर्धा भूतभावनः। रजः प्रवर्तको ब्रह्मा मरीचादिपितामहः वेदकर्ता यज्ञकर्ता सर्वकर्तामितात्मकः। अनेकसृष्टिकर्ता च दशधा सृष्टिकारकः। यज्ञाङ्गो यज्ञवाराहो भूधरो भूमिपालकः। सेतुर्विधरणो जैत्रो हिरण्याक्षान्तकः सुरः दितिकश्यपकामैकहेतु सृष्टिप्रवर्तकः। देवाभयप्रदाता च वैकुण्ठाधिपतिर्महान् सर्वगर्वप्रहारी च सनकाद्यखिलार्थदः। सर्वाश्वासनकर्ता च भक्ततुल्याहवप्रदः काललक्षणहेतुश्च सर्वार्थज्ञापकपरः। भक्तोन्नतिकरः सर्वप्रकारसुखदायकः नानायुद्धप्रहरणो ब्रह्मशापविमोचकः। पुष्टिसर्गप्रणेता च गुणसृष्टिप्रवर्तकः कर्दमेष्टप्रदाता च देवहूत्यखिलार्थदः। शुक्लनारायणः सत्यकालधर्मप्रवर्तकः ज्ञानावतारः शान्तात्मा कपिलः कालनाशकः। त्रिगुणाधिपति सांख्यशास्त्रकर्ता विशारदः सर्गदूषणहारी च पुष्टिमोक्षप्रवर्तकः। लौकिकानन्ददाता च ब्रह्मानन्दप्रवर्तकः भक्तिसिद्धान्तवक्ता च सगुणज्ञानदीपकः। आत्मप्रदः पूर्णकामो योगात्मा योगभावितः जीवन्मुक्तिप्रदः श्रीमानन्यभक्तिप्रवर्तकः। कालसामर्थ्यदाता च कालदोषनिवारकः गर्भोत्तमज्ञानदाता कर्ममार्गनियामकः। सर्वमार्गनिराकर्ता भक्तिमार्गैकपोषकः। सिद्धिहेतु सर्वहेतु
सर्वाश्चर्यैककारणम् चेतनपतिः समुद्रपरिपूजितः सांख्याचार्यस्तुतः सिद्धपूजितः सर्वपूजितः इति तृतीयस्कन्धनामानि। चतुर्थस्कन्ध विसर्गलीला। विसर्गकर्ता सर्वेशः कोटिसूर्यसमप्रभः अनन्तगुणगम्भीरो महापुरुषपूजितः अनन्तसुखदाता च ब्रह्मकोटिप्रजापतिः सुधाकोटिस्वास्थ्यहेतुः कामधुक्कोटिकामदः समुद्रकोटिगम्भीरस्तीर्थकोटिसमाह्वयः सुमेरुकोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो वायुकोटिमहाबलः कोटीन्दुजगदानन्दी शिवकोटिप्रसादकृत् सर्वसद्गुणमाहात्म्यः सर्वसद्गुणभाजनम् मन्वादिप्रेरको धर्मो यज्ञनारायणः परः आकूतिसूनुर्देवेन्द्रो रुचिजन्माभयप्रदः दक्षिणापतिरोजस्वी क्रियाशक्ति परायणः दत्तात्रेयो योगपतिर्योगमार्गप्रवर्तकः अनसूयागर्भरत्नमृषिवंशविवर्धनः गुणत्रयविभागज्ञश्चतुर्वर्गविशारदः नारायणो धर्मसूनुर्मूर्ति पुण्ययशस्करः सहस्रकवचच्छेदी तपःसारो नरप्रियः विश्वानन्दप्रदः कर्मसाक्षी भारतपूजितः अनन्ताद्भुतमाहात्म्यो बदरीस्थानभूषणम् जितकामो जितक्रोधो जितसङ्गो जितेन्द्रियः उर्वशी प्रभव स्वर्गसुखदायी स्थितिप्रदः अमानिमानदो गोप्ता भगवच्छास्त्रबोधकः ब्रह्मादिवन्द्यो हंस श्रीर्माया वैभवकारणम् विविधानन्तसर्गात्मा विश्वपूरणतत्परः यज्ञजीवनहेतुश्च यज्ञस्वामीष्टबोधकः नानासिद्धान्तगम्यश्च सप्ततन्तुश्च षड्गुणः प्रतिसर्गजगत्कर्ता नानालीलाविशारदः ध्रुवप्रियो ध्रुवस्वामी चिन्तिताधिकदायकः दुर्लभानन्तफलदो दयानिधिरमित्रः अङ्गस्वामी कृपासारो वैन्यो भूमिनियामकः भूमिदोग्धा प्रजा प्राणपालनैकपरायणः यशोदाता ज्ञानदाता सर्वधर्मप्रदर्शकः
पुरञ्जनो जगन्मित्रं विसर्गान्तप्रदर्शकः प्रचेतसां पतिश्चित्रभक्तिहेतुर्जनार्दनः स्मृतिहेतुब्रह्मभावसायुज्यादिप्रदः शुभ विजये इति चतुर्थस्कन्धः नामानि। पञ्चमस्कन्धः स्थानलीला। स्थितिलीलाब्धिरच्युतो विजयप्रदः स्वसामर्थ्यप्रदो भक्तकीर्तिहेतुरधोक्षजः प्रियव्रतप्रियस्वामी स्वेच्छावादविशारदः संज्ञगम्यः स्वप्रकाशः सर्वसङ्गविवर्जितः इच्छायाञ्च समर्यादस्त्यागमात्रोपलम्भनः अचिन्त्यकार्यकर्ता च तर्कागोचरकार्यकृत् शृङ्गाररसमर्यादाग्निध्ररसभाजनम् नाभीष्टपूरकः कर्ममर्यादादर्शनोत्सुकः सर्वरूपोद्भूततमो मर्यादा पुरुषोत्तमः सर्वरूपेषु सत्यात्मा कालसाक्षी शशिप्रभः मेरुदेवी व्रतफलमृषभो भगलक्षणः जगत्सन्तर्पको मेघरूपी देवेन्द्रदर्पः जयन्तीपतिरत्यन्तप्रमाणाशेषलौकिकः शतधान्यस्तभूतात्मा शतानन्दो गुणप्रसू वैष्णवोत्पादनपरः सर्वधर्मोपदेशकः परहंसक्रियागोप्ता योगचर्याप्रदर्शकः चतुर्थाश्रमनिर्णेता सदानन्दशरीरवान् प्रदर्शितान्यधर्मश्च भरतस्वाम्यपारकृत् यथावत् कर्म कर्ता च संगानिष्टप्रदर्शकः आवश्यक पुनर्जन्म कर्म मार्ग प्रदर्शकः यज्ञरूपं मृग शान्तः सहिष्णु सत्पराक्रमः रहुगणगतिज्ञश्च रहुगणविमोचकः भवाटवीतत्त्ववक्ता बहिर्मुखहिते रतः गयस्वामी स्थानवंशकर्ता स्थानविभेदकृत् पुरुषावयवो भूमिविशेषविनिरूपकः जम्बूद्वीपपतिर्मेरुनाभिपद्मरुहाश्रयः नानाविभूतिलीलाढ्यो गङ्गोत्पत्तिनिदानकृत् गङ्गामाहात्म्यहेतुश्च गङ्गारूपोऽतिगूढकृत् वैकुण्ठदेहहेत्वम्बुजन्मकृत् सर्वपावनः शिवस्वामी शिवोपास्यो गूढः संकर्षणात्मकः स्थानरक्षार्थमत्स्यादिरूपः सर्वैकपूजितः
भास्य नानारूपात्मा ज्योतिरूपो गतिप्रदः सूर्यनारायणो वेदकान्तिरुज्ज्वलवेशधृक् हंसोऽन्तरिक्षगमन सर्वप्रसवकारणम् आनन्दकर्ता वसुदो बुधो वाक्पतिरुज्ज्वलः कालात्मा कालकालश्च कालच्छेदकृदुत्तमः शिशुमारः सर्वमूर्तिराधिदैविकरूपधृक् अनन्तसुखभोगाढ्यो विवरैश्वर्यभाजनं सङ्कर्षणं दैत्यपति सर्वाधारो बृहद्वपुः अनन्तनरकच्छेदी स्मृतिमात्रार्तिनाशनः सर्वानुग्रहकर्ता च इति पञ्चम स्कन्धनामानि। षष्ठस्कन्ध पोषणपुष्टिलीला मर्यादाभिन्नशास्त्रकृत् कालान्तकभयच्छेदी नाम सामर्थ्यरूपधृक् उद्धारानर्ह गोप्त्रात्मा नामादिप्रेरकोत्तमः अजामिलमहादुष्टमोचको घविमोचकः धर्मवक्ता क्लिष्टवक्ता विष्णुधर्मस्वरूपधृक् सन्मार्गप्रेरको धर्ता त्यागहेतुर्धोक्षजः वैकुण्ठपुरनेता च दाससंवृद्धिकारकः दक्षप्रसादकध्वंसगुह्यस्तुतिविभावनः स्वाभिप्रायप्रवक्ता च मुक्तजीवप्रसूतिकृत् नारदप्रेरणात्मा च हर्यश्वब्रह्मभावनः शबलाश्वहितो गूढवाक्यार्थज्ञापनक्षमः गूढार्थज्ञापनः सर्वमोक्षानन्दप्रतिष्ठितः पुष्टिप्ररोहहेतुश्च दासैकज्ञातहृद्गतः शान्तिकर्ता सुहितकृत् स्त्रीप्रसूः सर्वकामधुक् पुष्टिवंशप्रणेता च विश्वरूपेष्टदेवता कवचात्मा पालनात्मा वरमोपचितिकारणं विश्वरूपशिरश्छेदी त्वाष्ट्रयज्ञविनाशकः वृत्रस्वामी वृत्रगम्यो वृत्रव्रतपरायणः वृत्रकीर्तिर्वृत्रमोक्षो मघवत्प्राणरक्षकः अश्वमेधः विर्भोक्ता देवेन्द्रामिव नाशकः संसारमोचकश्चित्रकेतुबोधन तत्परः मन्त्रसिद्धिः सिद्धिहेतु सुसिद्धिफलदायकः महादेवतिरस्कर्ता भक्त्यै पूर्वार्थनाशकः देवब्राह्मणविद्वेषवैमुख्यज्ञापकः शिवः आदित्यो दैत्यराजश्च महत्पतिरचिन्त्यकृत् मरुतां भेदकस्त्राता व्रतात्मा
प्रसूतिकृत् इति षष्ठ स्कन्धनामानि। सप्तम स्कन्ध ऊतिलीला। कर्मात्मा वासनात्मा च ऊतिलीलापरायणः समदैत्यसुरः स्वात्मा वैषम्यज्ञानसंश्रयः देहाद्युपाधिरहितः सर्वज्ञः सर्वहेतुवित् ब्रह्मवाक्स्थापनपरः स्वजन्मावधिकार्यकृत् सदसद्वासना हेतुस्त्रिसत्यो भक्तमोचकः। हिरण्यकशिपुद्वेषी प्रविष्टात्मातिभीषणः शान्तिज्ञानादिहेतुश्च प्रह्लादोत्पत्तिकारणम् दैत्यसिद्धान्तसद्वक्ता तपस्सार उदारधी दैत्यहेतुप्रकटनो भक्तिचिह्नप्रकाशकः। सद्वेषहेतु सद्वेषवासनात्मा निरन्तरः नैष्ठुर्यसीमा प्रह्लादवत्सलः सङ्गदोषः। महानुभावः साकारः सर्वाकारः प्रमाणभू स्तम्भप्रसूतिर्नृहरिर्नृसिंहो भीमविक्रमः विकटास्यो ललज्जिह्वो नखशस्त्रो जवोत्कटः हिरण्यकशिपुच्छेदी क्रूरदैत्यनिवारकः सिंहासनस्थः क्रोधात्मा लक्ष्मीभयविवर्धनः ब्रह्माद्यत्यन्तभयभूरपूर्वाचिन्त्यरूपधृत् भक्तैकशान्तहृदयो भक्तस्तुत्यः स्तुतिप्रियः भक्ताङ्गलेहनोद्धूतक्रोधपुञ्जः प्रशान्तधी स्मृतिमात्रभयत्राता ब्रह्मबुद्धिप्रदायकः गोरूपधार्यमृतपा शिवकीर्तिविवर्धन धर्मात्मा सर्वकर्मात्मा विशेषात्मा श्रमप्रभु संसारमग्नस्वोद्धरता सन्मार्गाखिलतत्त्ववाक् आचारात्मा सदाचारः इति सप्तम स्कन्धनामानि। अष्टमस्कन्ध मन्वन्तरलीला। मन्वन्तरविभावनः स्मृत्याशेषाशुभहरो गजेन्द्रस्मृतिकारणम् जातिस्मरणहेत्वैकपूजा भक्तिस्वरूपदः यज्ञो भयान्मनुत्राता विभुर्ब्रह्मव्रताश्रयः सत्यसेनो दुष्टघाती हरिर्गजविमोचकः वैकुण्ठो लोककर्ता च अजितो मृतकारणम् उरुक्रमो भूमिहर्ता सार्वभौमो बलिप्रियः
विभुः सर्वहितैकात्मा विश्वक्सेनः शिवप्रियः धर्मसेतुर्लोकधिति सुधामान्तरपालकः उपहर्ता योगपतिर्बृहद्भानुः क्रियापतिः चतुर्दश प्रमाणात्मा धर्मो मन्वादिबोधकः लक्ष्मीभोगैकनिलयो देवमन्त्रप्रदायकः दैत्यव्यामोहकः साक्षात् गरुडस्कन्धसंश्रयः लीलामन्दरधारी च दैत्यवासुकी पूजितः समुद्रोन्मथनायत्तो विघ्नकर्ता स्ववाक्यकृत् आदिकूर्मः पवित्रात्मा मन्दराघर्षणोत्सुकः श्वासैजदब्धिवार्वीचिः कल्पान्तावधिकार्यकृत् चतुर्दश महारत्नो लक्ष्मी सौभाग्यवर्धनः धन्वन्तरि सुधाहस्तो यज्ञभोक्तार्तिनाशनः आयुर्वेदप्रणेता च देवदैत्याखिलार्चितः बुद्धिव्यामोहको देवकार्यसाधनतत्परः स्त्रीरूपो मायया वक्ता दैत्यान्तःकरणप्रियः पायितामृतदेवांशो युद्धहेतुस्मृतिप्रदः सुमालिमालिवधकृन्माल्यवत् प्राणहारकः कालनेमिशिरश्छेदी दैत्ययज्ञविनाशकः इन्द्रसामर्थ्यदाता च दैत्यशेषस्थितिप्रियः शिवव्यामोहको मायी भृगुमन्त्रस्वशक्तिदः बलिजीवनकर्ता च स्वर्गहेतुर्व्रतार्चितः अदित्यानन्दकर्ता च कश्यपादितिसम्भवः उपेन्द्र इन्द्रावरजो वामनब्रह्मरूपदृक् ब्रह्मादिसेवितवपुर्यज्ञपावनतत्परः याज्ञोपदेशकर्ता च ज्ञापिता शेषसंस्थितिः सत्यार्थप्रेरकः सर्वहर्ता गर्वविनाशकः त्रिविक्रमस्त्रिलोकात्मा विश्वमूर्तिः पृथुश्रवा पाशबद्धबलि सर्वदैत्यपक्षोपमर्दकः सुतलस्थापितबलिः स्वर्गाधिक सुखप्रदः कर्मसम्पूर्तिकर्ता च स्वर्गसंस्थापितामरः ज्ञातत्रिविधधर्मात्मा महामीनोऽभिसंश्रयः सत्यव्रतप्रियो गोप्ता मत्स्यमूर्तिधृतश्रुति शहङ्गबद्धधृतक्षोणि सर्वार्थज्ञापको गुरुः इति अष्टम स्कन्धनामानि। नवमस्कन्ध ईशानुकथालीला। ईशसेवकलीलात्मा सूर्यवंशप्रवर्तकः
सोमवंशोद्भवकरो मनुपुत्रगतिप्रदः अम्बरीषप्रियः साधुर्दुर्वासो गर्वनाशकः ब्रह्मशापोपसंहर्ता भक्तकीर्तिविवर्धनः इक्ष्वाकुवंशजनकः सगराद्यखिलार्थदः भगीरथमहायत्नो गङ्गाधौताङ्घ्रिपङ्कजः ब्रह्मस्वामी शिवस्वामी सगरात्मजमुक्तिदः खट्वाङ्गमोक्षहेतुश्च रघुवंशविवर्धनः रघुनाथो रामचन्द्रो रामभद्रो रघुप्रियः अनन्तकीर्तिः पुण्यात्मा पुण्यश्लोकैकभास्करः कौशलेन्द्रः प्रमाणात्मा सेव्यो दशरथात्मजः लक्ष्मणो भरतश्चैव शत्रुघ्नो व्यूहविग्रहः विश्वामित्रप्रियो दान्तस्ताडकावधमोक्षदः वायव्यास्त्राब्धिनिक्षिप्तमारीचश्च सुबाहुः वृषध्वजधनुर्भङ्गप्राप्तसीतामहोत्सवः सीतापतिर्भृगुपतिगर्व पर्वतनाशकः अयोध्यास्थमहाभोगयुक्तलक्ष्मीविनोदवान् कैकेयीवाक्यकर्ता च पितृवाक्परिपालकः वैराग्यबोधको नन्यसात्विकस्थानबोधकः अहल्यादुःखहारी च गुहस्वामी सलक्ष्मणः चित्रकूटप्रियस्थानो दण्डकारण्यपावनः शरभङ्गसुतीक्ष्णादिपूजितो गस्त्यभाग्यभू ऋषिसम्प्रार्थितकृतिर्विराधवधपण्डितः छिन्नशूर्पणखानासः खरदूषणघातकः एकबाणहतानेकसहस्रबलराक्षसः मारीचघाती नियतसीतासम्बन्धशोभितः सीतावियोगनाट्यश्च जटायुर्वधमोक्षदः शबरीपूजितो भक्तहनुमत्प्रमुखावृतः दुन्दुभ्यस्थिप्रहरण सप्ततालविभेदनः सुग्रीवराज्यदो वालिघाती सागरशोषणः सेतुबन्धनकर्ता च विभीषणहितप्रदः रावणादिशिरश्छेदी राक्षसाघौघनाशकः सीताभयप्रदाता च पुष्पकागमनोत्सुकः अयोध्यापतिरत्यन्तसर्वलोकसुखप्रदः मथुरापुरनिर्माता सुकृतज्ञस्वरूपदः जनकज्ञानगम्यश्च ऐलान्तप्रकटश्रुतिः हैहयान्तकरो रामो दुष्टक्षत्रविनाशकः सोमवंशहितैकात्मा यदुवंशविवर्धनः इति नवं स्कन्धनामानि।
पूर्वार्धदशम स्कंध निरोधलीला। परब्रह्मावतरण केशव क्लेशनाशनः भूमिभारावतरणो भक्तार्थाखिलमानसः सर्वभक्तनिरोधात्मा लीलानन्तनिरोधकृत् भूमिष्ठपरमानन्दो देवकी शुद्धिकारणम् वसुदेवज्ञाननिष्ठसमजीवनिवारकः सर्ववैराग्यकरणस्वलीलाधारशोधकः मायाज्ञापनकर्ता च शेषसंभारसंभृति भक्तक्लेशपरिज्ञाता तन्निवारणतत्परः आविष्टवसुदेवांशो देवकी गर्भभूषणम् पूर्णतेजोमयः पूर्णः कंसादृश्य प्रतापवान् विवेकज्ञानदाता च ब्रह्माद्यखिलसंस्तुतः सत्यो जगत्कल्पतरुर्नानारूपविमोहनः भक्तिमार्गप्रतिष्ठाता विद्वन्मोहप्रवर्तकः मूलकालगुणद्रष्टा नयनानन्दभाजनम् वसुदेवसुखाब्धिश्च देवकी नयनामृतं पितृमातृस्तुतः पूर्वसर्ववृत्तान्तबोधकः गोकुलागतिलीलाप्तवसुदेवकरस्थिति सर्वेशत्वप्रकटनो मायाव्यत्ययकारकः ज्ञानमोहितदुष्टेशः प्रपञ्चस्मृतिकारणम् यशोदानन्दनो नन्दभाग्यभूगोकुलोत्सवः नन्दप्रियो नन्दसूनुर्यशोदायास्तनन्दयः पूतनासुपयः पाता मुग्धभावातिसुन्दरः सुन्दरी हृदयानन्दो गोपीमन्त्राभिमन्त्रितः गोपालाश्चर्यरसकृत् शकटासुरखण्डनः नन्दं व्रजजनानन्दी नन्दभाग्यमहोदयः तृणावर्तवधोत्साहो यशोदाज्ञानविग्रहः बलभद्रप्रियः कृष्णः सङ्कर्षणसहायवान् रामानुजो वासुदेवो गोष्ठाङ्गणगतिप्रियः किङ्किणीरवभावज्ञो वत्सपुच्छावलम्बनः नवनीतप्रियो गोपीमोहसंसारनाशकः गोपबालकभावज्ञश्चौर्यविद्याविशारदः मृत्स्नाभक्षणलीलास्य माहात्म्यज्ञानदायकः धराद्रोणप्रीतिकर्ता दधिभाण्डविभेदनः दामोदरो भक्तवश्यो यमलार्जुनभञ्जनः बृहद्वनमहाश्चर्यो वृन्दावनगतिप्रियः वत्सघाती बालकेलिर्बकासुरनिषूदनः
अरण्यभोक्ताप्यथवा बाललीलापरायणः प्रोत्साहजनकश्चैव मघासुरनिषूदनः व्यालमोक्षत्रदः पुष्टो ब्रह्ममोहप्रवर्धनः अनन्तमूर्तिः सर्वात्मा जङ्गमस्थावराकृतिः ब्रह्ममोहनकर्ता च स्तुत्य आत्मा सदा प्रियः पौगण्डलीलाभिरतिर्गोचारणपरायणः वृन्दावनलटागुल्मवृक्षरूपनिरूपकः नाथब्रह्म प्रकटनो वयः प्रतिकृतिस्वनः बहिनृत्यानुकरणो गोपालानुकृतिस्वनः सदाचारप्रतिष्ठाता बलश्रमनिराकृतिः तरुमूलकृताशेषतल्पशायी सखिस्तुतः गोपालसेदितपदः श्रीलालितपदाम्बुजः गोपसम्प्रार्थितफलदाननाशितधेनुकः कालेयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दृष्टिसञ्जीविताशेषगोपगोपिका लीलासम्पीतदावाग्नि कलम्बवधपण्डितः दावाग्न्यावृतगोपालदृष्ट्याच्छादनवह्निपः वर्षाशरद्विभूतिश्रीर्गोपीकामप्रबोधक गोपीरत्नस्तुताशेषवेणुवाद्यविशारदः कात्यायनीव्रतव्याज सर्वभावाश्रिताङ्गनः सत्सङ्गतिस्तुतिव्याजस्तुतवृन्दावनाङ्घ्रिपः गोपक्षुच्छान्ति संव्याजविप्रभार्या प्रसादकृत् हेतुप्राप्तेन्द्रयागस्वकार्यगोत्सवबोधकः शैलरूपकृताशेषरसभोगसुखावः लीलागोवर्धनोद्धारपालितस्वव्रजप्रियः गोपस्वच्छन्दलीलार्थगर्गवाक्यार्थबोधक इन्द्रधेनुस्तुतिप्राप्त गोविन्देन्द्राभिधानवान् व्रतादिधर्मसंसक्तनन्दक्लेशविनाशक नन्दादिगोपमात्रेष्टवैकुण्ठगतिदायकः वेणुवादस्मरक्षोभमत्तगोपीविमुक्तिदः सर्वभावप्राप्तगोपीसुखसंवर्धनक्षमः गोपीगर्वप्रणाशार्थतिरोधानसुखप्रदः कृष्णभावव्याप्तविश्वगोपीभावितवेषधित् राधाविशेषसंभोगप्राप्तदोषनिवारक परमप्रीतिसङ्गीतसर्वाद्भुतमहागुण मानपनोदनाकन्दगोपीतिष्ठिमहोत्सव गोपिकाव्याप्तसर्वाङ्ग स्त्रीसम्भाषा विशारद रासोत्सवमहासख्यगोपीसम्भोगसागर
जलस्थलरतिव्याप्तगोपी दृष्ट्यभिपूजितः शास्त्रानपेक्षकामैकमुक्तिद्वारविवर्धनः सुदर्शनं हा सर्पग्रस्तनन्दविमोचकः गीतमोहितगोपीधृक् शङ्खचूडविनाशकः गुणसङ्गीतसन्तुष्टिर्गोपीसंसारविस्मृतिः अरिष्टमथनो दैत्यबुद्धिव्या मोहकारक केशिघाति नारदेष्टो व्योमासुरविनाशकः अक्रूरभक्तिसम्राटपादरेणुमहानिधि रथावरोह शुद्धात्मा गोपीमानसहारकः हृदसन्दर्शिता शेषवैकुण्ठा क्रूरसंस्तुता मथुरागमनोत्साहो मथुराभाग्यभाजनम् मथुरानगरे शोभादर्शनोत्सुकमानसः दुष्टरञ्जकघाति च भायकार्चितविग्रह वस्त्रमाला सुशोभाङ्ग कुब्जाले अनुभूषित कुब्जासुरूपकर्ता च कुब्जारतीवरप्रद प्रसादरूपसन्तुष्ट हरकोदण्डखण्डनहति शकलाहतकंसाप्तधनुरक्षकसैनिकः जाग्रत्स्वप्नभयव्याप्तं मृत्युलक्षणबोधकः मथुरामल्ल ओजस्वी मल्लयुद्धविशारदः सत्याकुवलया पीडघाति चाणूरमर्दनः लीलाहत महामल्ल शलतोषलघातकः कंसान्तको जितामित्रो वसुदेवविमोचकः ज्ञाततत्त्वपितृज्ञानमोहनामृतवाङ्मयः उग्रसेनप्रतिष्ठाता यादवाधिविनाशकः नन्दादिसान्त्वनकरो ब्रह्मचर्यव्रते स्थितः गुरुशुश्रूषणपरो विद्यापारमितेश्वरः सान्दीपनिमृतापत्यदाता कालान्तकादिजित् गोकुलाश्वासनपरो यशोदानन्दपोषकः गोपिकाविरह व्याजमनोगतिरतिप्रदः समुद्धव भ्रमरवाक् गोपिकामोहनाशकः कुब्जारतिप्रदो क्रूरप्रवृत्तीकृतभूगृहः वृथा दुःखप्रणेता च पाण्डवानां सुखप्रदा इति पूर्वार्धदशम स्कन्धनामानि उत्तरार्धदशमस्कन्ध निरोधलीला
जरासन्धसमानितसैन्यघाती विचारकः यवनव्याप्तमथुराजनदत्तकुशस्थलिः द्वारकाद्भुतनिर्माणविस्मापितसुरासुरः मनुष्यमात्रभोगार्थभूम्यानितेन्द्रवैभवः यवनव्याप्तमथुरानिर्गमानन्दविग्रहः मुचुकुन्दमहाबोधयवनप्राणदर्पः मुचुकुन्दस्तुताशेषगुणकर्ममहोदयः फलप्रदानसन्तुष्टिर्जन्मान्तरितमोक्षदः शिवब्राह्मणवाक्याप्तजयभीतिविभावनः प्रवर्षणप्रार्थिताग्निदानपुण्यमहोत्सवः रुक्मिणीरमणः कामपिता प्रद्युम्नभावनः स्यमन्तकमणिव्याजप्राप्तजाम्बवतीपतिः सत्यभामा प्राणपतिः कालिन्दीरतिवर्धनः मित्रविन्दापतिः सत्यापतिर्वृषनिषूदनः भद्रावाञ्छितभर्ता च लक्ष्मणावरणक्षमः इन्द्रादिप्रार्थितवधनरकासुरसूदनः मुरारे पीठहन्ता च ताम्रादिप्राणहारकः षोडशस्त्रीसहस्रेशः छत्रकुण्डलदानकृत् पारिजातापहरणो देवेन्द्रमदनाशकः रुक्मिणी समसर्वस्त्रिसाध्यभोगरतिप्रदः रुक्मिणी परिहासोक्तिवाक्तिरोधानकारकः पुत्रपौत्रमहाभाग्यगृहधर्मप्रवर्तकः शम्बरान्तकसत्पुत्रविवाहहतरुक्मिकः उशापहृतपौत्रश्रीर्बाणबाहुनिवारकः शीतज्वरभयव्याप्तज्वरसंस्तुतषड्गुणः शङ्करप्रतियोद्धा च द्वन्द्वयुद्धविशारदः नृगपापप्रभेत्ता च ब्रह्मस्वगुणदोषदृक् विष्णुभक्तिविरोधैकब्रह्मस्वविनिवारकः बलभद्राहितगुणो गोकुलप्रीतिदायकः गोपीस्नेहैकनिलयो गोपीप्राणस्थितिप्रदः वाक्यातिगामी यमुनाहलाकर्षणवैभवः पौण्ड्रकत्याजितस्पर्ध काशीराजविभेदनः काशीनिदाहकरणः शिवभस्मप्रदायकः जिविदप्राणघाती च कौरवाखर्वगर्वनुत् लाङ्गलाकृष्टनगरी संविघ्नाखिलनागरः प्रपन्नाभयदः साम्बप्राप्तसन्मानभाजनम् नारदान्विष्टचरणो भक्तविक्षेपनाशकः सदाचारैकनिलयः सुधर्माध्यासितासनः जरासन्धावरुद्धेन विज्ञापितनिजक्लमः मन्त्युद्धवादिवाक्योक्तप्रकारेकपरायणः राजसूयादिमखकृत् सम्प्रार्थितसहायकृत् इन्द्रप्रस्थप्रयाणार्थमहत्संभारसंभृतिः जरासन्धवधव्याजमोचिताशेषभूमिपः सन्मार्गबोधको यत्निक्षितिवारणतत्परः शिशुपालः दिव्याजयशापविमोचकः दुर्योधनाभिमानाभि
विशोषबाणहृकोदरः महादेववरप्राप्तपुरुषाल्वविनाशकः दन्तवक्त्रवधव्याजविजयाघौघनाशकः विदुरथ प्राणहर्ता न्यस्तशस्त्रास्त्रविग्रहः उपधर्मविलिप्ताङ्गसूतघाती वरप्रदः बल्वलप्राणहरणपालितर्षिश्रुतिक्रियः सर्वतीर्थाघनाशार्थतीर्थयात्राविशारदः ज्ञानक्रियाविभेदेष्टफलसाधनतत्परः सारथ्यादिक्रियाकर्ता भक्तवश्यत्वबोधकः सुदामारङ्कभार्यार्थभूम्यानितेन्द्रवैभवः रविग्रहनिमित्ताप्तकुरुक्षेत्रैकपावनः नृपगोपी समस्तस्त्रीपावनार्थाखिलक्रियः ऋषिमार्गप्रतिष्ठाता वसुदेवमखक्रियः वसुदेवज्ञानदाता देवकी पुत्रदायकः अर्जुनस्त्रीप्रदाता च बहुलाश्वस्वरूपदः श्रुतदेवेष्टदाता च सर्वश्रुतिनिरूपितः महादेवाद्यतिश्रेष्ठो भक्तिलक्षणनिर्णयः वृकग्रस्तशिवत्राता नानावाक्यविशारदः नरगर्वविनाशार्थहृतब्राह्मणबालकः लोकालोकपरस्थानस्थितबालकदायकः द्वारकास्थमहाभोगनानास्त्रीरतिवर्धनः मनस्तिरोधानकृतव्यग्रस्त्रीचित्तभावितः इति उत्तरार्धदशम् स्कन्धनामानि एकादशस्कन्ध मुक्तिलीला मुक्तिलीलाविहरणो मौशलव्याजसंहृतिः श्रीभागवतधर्मादिबोधको भक्तिनीतिकृत् उद्धवज्ञानदाता च पञ्चविंशतिधा गुरुः आचारभक्तिमुक्त्यादिवक्ता शब्दोद्भवस्थिति हंसो धर्मप्रवक्ता च सनकाद्युपदेशकृत् भक्तिसाधनवक्ता च योगसिद्धिप्रदायकः नानाविभूतिवक्ता च शुद्धधर्मावबोधकः मार्गत्रयविभेदात्मा नानाशङ्कानिवारकः भिक्षुगीताप्रवक्ता च शुद्धसाङ्ख्यप्रवर्तकः मनोगुणविशेषात्मा ज्ञापकोक्तपुरूरवा पूजाविधिप्रवक्ता च सर्वसिद्धान्तबोधकः लघुस्वमार्गवक्ता च स्वस्थानगतिबोधकः यादवाङ्गोपसंहर्ता सर्वाश्चर्यगतिक्रियः इति एकादश स्कन्धनामानि द्वादश स्कन्ध आश्रयलीला
कालधर्मविभेदार्थवर्णनाशनतत्परः बुद्धो गुप्तार्थवक्ता च नानाशास्त्रविधायकः नष्टधर्ममनुष्यादिलक्षणज्ञापनोत्सुकः आश्रयैकगतिज्ञाता कल्किः कलिमलापहः शास्त्रवैराग्यसम्बोधो नानाप्रलयबोधकः विशेषतः शुकव्याजपरीक्षिज्ञानबोधकः शुकेष्टगतिरूपात्मा परीक्षिद्देहमोक्षदः शब्दरूपो नादरूपो वेदरूपो विभेदनः व्यासः शाखाप्रवक्ता च पुराणार्थप्रवर्तकः मार्कण्डेयप्रसन्नात्मा वटपत्रपुटेशयः मायाव्याप्तमहामोहदुःखशान्तिप्रवर्तकः महादेवस्वरूपश्च भक्तिदाता कृपानिधिः आदित्यान्तर्गतः कालः द्वादशात्मासु पूजितः श्रीभागवतरूपश्च सर्वार्थफलदायकः इति 12 स्कन्धनामानि। इतीदं कीर्तनीयस्य हरेर्नामसहस्रकं 75विस्तीर्णम् पुराणान्तरभाषितम् य एतत् प्रातरुत्थाय श्रद्धावान् सुसमाहितः जपेदर्थाहितमति स गोविन्दपदं लभे सर्वधर्मविनिर्मुक्तः सर्वसाधनवर्जितः एतद्धारणमात्रेण कृष्णस्य पदवीं व्रजे हर्यावेशितचित्तेन श्रीभागवतसागरात् समुद्धृतानि नामानि चिन्तामणिनिभानिः कण्ठस्थितान्यर्थदीप्त्या बाधन्ते ज्ञानजं तमः भक्तिं श्रीकृष्णदेवस्य साधयन्ति विनिश्चितम् किं बहुतेन भगवान् नामभिस्तुतः षड्गुणः आत्मभावं नयत्याशु भक्तिं च कुरुते दृढा यः कृष्णभक्तिमिह वाञ्छति साधनौघैर्नामानि भासुरयशांसि जपेत् स नित्यं तं वै हरिस्वपुरुषं कुरुतेति शीघ्रम् आत्मार्पणं समधिगच्छति भावतुष्टः श्रीकृष्ण कृष्ण सख वृष्णिवृषावनिदृग् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोपवनिताव्रजभृत्यगीत तीर्थश्रवः श्रवणमङ्गल पाहि भृत्यान् तीर्थश्रवः श्रवणमङ्गल पाहि भृत्यान् तीर्थश्रवः श्रवणमङ्गल पाहि भृत्यान् इति
इति श्रीवल्लभाचार्य समुद्रितम् श्रीपुरुषोत्तम नाम सहस्रस्तोत्रं सम्पूर्णम्।